श्री महालक्ष्मी स्तोत्रम् पुरंदर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततम् महालक्ष्मी नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षधात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पद्यनिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणा गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणायज्ञकामिनी अतिथिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने गव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारगं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्दानां शिशूनां शैशवे सजा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपदः मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुलगनैः सह प्रणनाम साश्रुनेत्रो मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे शत्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरं केशवाय ददौ लक्ष्मीः सन्तुष्टा सुरसंसती ययुर्देवाश्च सन्तुष्टाः
स्वस्वं स्थानं च नारद देवी ययौ हरे स्थानं हृष्टाक्षीरोदशायिनः ययदुश्चैव स्वगृहं ब्रह्मशानो च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यम् त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवे नृणाम् सिद्धस्तोत्रं यदि पठेत् मासमेकं तु सन्ततम् महासुखी च राजेन्द्रो भविष्यति न संशयः।